मध्यधनुस्वगं सहस्राक्षस्येषु निशीनिशल्यानां मुखासिवो नः सुमना भव विद्यं धनकमद्दिनो विशल्यो मानवागं पुरा अरे सन्नस्येषवाहुरस्य निशङ्कतिः याते निर्भेटुस्तमहस्ते बभूव ते धनुः तयास्मान् विष्णुतस्त्वमयुक्ष्मया पविभुजा नमः पंचते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सुकाविभ्यो जगागं सभ्यो मुष्णतां पतये नमो नमो सिमभ्यो रक्तं जभ्यपुष्टानां पतये नमो पुष्णीशिनी गिरिचराय कुञ्चानां पतये नमो नमः पार्वती पतये हर हर महादेव शंभो शंकर ओं नमो नमो वनाभ्यस्त्रगुं हरिभ्यश्च ओं नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च ओं नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च ओं नमो नमो गणेभ्यो गणपतिभ्यश्च ओं नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च ओं नमो नमो महाभ्यक्षुल्लगे च नमो नीलग्रीवायुतिगन्धाय च नमः कमग्नियुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरे च नमो पौरस्वाय च वामनाय च नमः शंभो शंकर पार्वती पतये हर हर महादेव शंभो शंकर ओम नमो ज्येष्ठाय कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च वगल्भाय च नमो जगन्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसर्याय च नमो याव्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः गोप्याय च भट्याय च नमो ओम्राय च नमः शंभवे च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शंभवे च मयो भवे च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च नमस्ते ध्याय च कूल्याय च सत्याय च रजस्याय च नमो लोक्याय येषां पुरुषाणाम् येषां पशूनाम् आभेदमानो येषां किञ्चनामवदो याते रुद्रशिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी दयानो मृणजीवसे दिवाकं रुद्राय तपसे कवर्धिने क्षतमागं प्रियामानस्तरुगो रुद्रभीलिशः मानस्तो केतने मान आयुशीलग्रीवास्य दिगन्धा शर्मा अदक्षमाचराः ये भूतानामधिपतयो विसिकासक्तपत्निनः ये अन्येषु विविध्यन्ति पात्रेषु विवतो जनाः ये पदां पदिरक्षय ऐरभृताय व्युगः ये तीर्थानि प्रचरन्ति शुकावन्तोनि सङ्गिनः य एतावन्नश्च भूयागं तस्य दिशो रुद्रावितस्थिरे तेषागं सहस्रयोजने वधन्मानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वर्षवशमस्तेभ्यो दश प्राचेदश दक्षिणात् दशोचेत्तशोद्भास्तेभ्यो नमस्ते नो मृळयन्तु तेयं विष्णो यश्च लोक्वेष्टितं वो गम्भे ददामि ॐ त्रयोदकं उर्वारुकमिव बन्धमुक्षीयं हर महादेव शंभो शंकर अग्ना विष्णु सदोष सेवा वदन्तु भाङ्गिरः तम आत्मा च मे तनुश्च मे शक्म च मे वर्म च मे इङ्गानि च मे स्थानि च मे पदुवंशि च मे शरीराणि च मे यक्षं च माधिपत्यं च मे मन्युश्च मे भामश्च मे वश्च मे भश्च मे जेवा च मे महिमा च मे परिमा च मे प्रतिमा च मे वर्ष्मा च मे द्रागुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगत् रुद्धिश्च मे क्लुप्तं च मे कृतिश्च मे भतिश्च मे सुमतिश्च मे रुकामश्च मे कामं च मे पुष्टिश्च मे विभु च मे प्रभु च मे भयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्वपुश्च मे श्यामं च मे लोहं च मे अग्निश्च मे आपश्च मे वीरश्च मे औषधयश्च मे कृष्णभक्षं च मे कृष्णभक्षं च मे ग्राम्याश्च मे पशव आरण्याश्च इत्येन कल्पन्तां वित्तं च मे वित्तिश्च मे अंतरिक्षं च मे इंद्रश्च मे द्यौश्च मे इंद्रश्च मे दिशश्च मे इंद्रश्च मे ऊर्ध्वा च मे इंद्रश्च मे प्रजापतिश्च मे शुचश्च मे चमसाश्च मे ग्रावानश्च मे स्वरवश्च मे परवाश्च मे दिशमणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभौमश्च मे यजुश्च मे दीक्षा च मे तमश्च मे ऋतुश्च मे पंच च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पंचदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पंचविंशतिश्च मे समाहिंश्च मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुरता अतो ध्यायागश्च पुरुषः पादो अवश्य विश्वाभूतानि
निपातस्यामृतं दिवे निपातोद्भवदै पुरुषः पादोऽस्येह भवात् पुनः अतो विश्वं व्यग्रावतु शासनानशने अभि तस्मात् विराट जायत विराजो अधिपुरुषात् तस्मात् जाता अजामयः यत्पुरुषं यददुः कथिताव्य कल्पयन् कारुणमासीत् बाहुराजन्यः पुनः पूर्वतदस्य यद्वैषं श्रुतो अजायत शक्रप्रविद्वान् कवे तान्यस्य मायया सत्पानमयजामहे मृत्युवे स्वाहा